अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। ऐभोः मान्याः, अद्य कथमं दिनम्? चतुर्थं दिनम्। अद्य चतुर्थं दिनं, 30 दिवसीय संस्कृतभाषाशिक्षणवर्गस्य चतुर्थं दिनम्। अन्तिमं सत्रम्, इदानीम् अन्तिमं सत्रं श्रवणकौशलवर्धनार्थं भवति। संस्कृतपण्डिताः आगच्छन्ति, संस्कृतप्रवचनं कुर्वन्ति, अस्माकं श्रवणकौशलं वर्धयन्ति। अवगच्छन्ति सर्वे? अस्मिन् सत्रे संस्कृतप्रवचनं कर्तुम् अत्र समागताः सन्ति प्राचार्याः रामुलु महोदयाः। अहं तान् सविनयं प्रार्थये सभां वेदिकां अलङ्कुर्वन्तु। तेषां संक्षिप्तं परिचयं प्रस्तौमि। प्रोफेसर ए रामुलु महोदयाः उस्मानिया विश्वविद्यालयस्य संस्कृतविभागस्य विभागाध्यक्षाः आसन्। MA संस्कृतं संस्कृते MA उपाधिं, तेलुगु साहित्येपि MA उपाधिं, हिस्ट्री इतिहासेपि MA उपाधिं च अलभन्त। मीमांसा फिलासफी इत्यस्मिन् विषये PhD उपाधिमपि अलभन्त। 30 पुस्तकानि रचितानि, 60 शोधपत्राणि समर्पितानि, 60 राष्ट्रीयसङ्गोष्ठीषु अन्ताराष्ट्रीयसङ्गोष्ठीषु भागं गृहीतवन्तः। एकं माइनर रिसर्च प्रोजेक्ट, मेजर रिसर्च प्रोजेक्ट समापितवन्तः, सम्पादितवन्तः। 4 MPhil शोधछात्राः एतेषाम् आध्वर्यवे उपाधिं प्राप्तवन्तः। 10 छात्राः शोधछात्राः PhD उपाधिं प्राप्तवन्तः। नेशनल अवार्ड्स् 3 जातीयपुरस्काराः प्राप्ताः। अनन्तरं बोर्ड ऑफ स्टडीज रूपेण सेवां कृतवन्तः। अधुना सुरभारती इति काचित् प्रतिष्ठा संस्था अस्ति। उस्मानिया विश्वविद्यालयस्य परिसरे सुरभारती इति अपरा एतादृशी संस्था अस्ति। सा संस्था अपि संस्कृतप्रचाराय च कटिबद्धा अस्ति। पूर्वं प्रोफेसर बी नरसिंहाचार्य महोदयः तत्र संस्कृतप्रशिक्षणं ददाति स्म। इदानीं प्रोफेसर रामुलु महोदयाः तद् दायित्वं वहन्ति। अस्माकं सर्वेषां पक्षतः तेभ्यः स्वागतं व्याहरामि। एते महाभारतम् इति इतिहासकाव्यम् अधिकृत्य अस्मान् उद्बोधयन्ति। वयं सर्वे सश्रद्धं शृणुमः। अहं प्रार्थये तस्य आरम्भं। सभाय नमः। वरलक्ष्मीव्रतं वरलक्ष्मी अत्रे वर्तते, स्वाहा वर्तते। तदेव अस्माकं सुहृदः सर्वेपि भारतम् अवश्यं ज्ञातव्यं। यदि भारतीयः इति सम्पूर्णतया वक्तुं तदा एव शक्यते यदा भारतं जानीमः। यदि भारतं न जानीमः तदा वयं भारतीयाः इति वक्तुं न शक्यते एव। यन्न भारते तन्न भारते इति, भारतदेशे यत् वर्तते तत्सर्वमपि भारते वर्तते एव। धर्मे च अर्थे च कामे च मोक्षे च भरतर्षभा यदि हास्ति तदन्यत्र यन्ने हास्ति न तत् क्वचित् इति एषः कोशग्रन्थः, एन्सैक्लोपीडिया, द बिगेस्ट बुक इन द एंटायर यूनिवर्स। एतादृशं ग्रन्थं न भविष्यति, न भूतं, न भवति च। 1,00,000 श्लोकात्मकं ग्रन्थं, न केवलं परिमाणेन बृहत्, विषयरीत्यापि बृहत् ग्रन्थः महाभारतम्। महाभारतमिति, भारतमिति न महाभारतं। महत्वात् भारवत्वा
चर्चा महाभारतमुच्यते इति। महाभारते सर्वमपि 18 संख्यासम्बद्धमेव वर्तते। महाभारते 18 पर्वाणि सन्ति। भारतसारभूतायां भगवद्गीतायामपि कति अध्यायाः सन्ति? 18 एव। भारतं नाम युद्धः। युद्धः कति दिनं सञ्जातम्? 18 दिनानि। युद्धः नाम सेना। युद्धे कति अक्षौहिण्यः सन्ति? 18 एव। युद्धानन्तरमपि कति जीवितवन्तः? केवलं 18 एव। सर्वेपि मृताः। अतः तस्य नाम 18 इति करणीयमिति वेदव्यासस्य मनसि आसीत्। अतः एव तस्य ग्रन्थस्य नामकरणं किं कृतं तेन? नारायणं नमस्कृत्य देवीं सरस्वतीं चैव ततो जयमुदीरयेत् उक्तं। जयं नाम एकः अर्थः विजयः इति। धर्मस्य अधर्मोपरि विजयः, पाण्डवानां कौरवोपरि विजयः, सतः असत उपरि विजयः। जयः इति अर्थः विजयः इति वर्तते, किन्तु जयः नाम वेदव्यासस्य मनसि यद् वर्तते जा कचटतपादिवर्गरि च जकारस्य संख्या का अख ढ ङ च ज अष्ट संख्या जकारस्य। यकारस्य संख्या का यावाराला प्रथम 8 प्लस 1 नव न भवति, प्लस नास्ति। 8 1 अंकानां वामतो गति किल? अंकानां वामतो गति नाम 1 8 नाम 18 इति ज्ञापयितुमेव तस्य नामकरणं कृतं जयः इति। कथा ज्ञायते एव। गंगा लोकपावनी गंगा। शन्तनुः गंगां परिणीतवान्। शन्तनुः भारतस्य मूलपुरुषः। शन्तनुः गंगया विवाहं कृतवान्। तयोः पुत्रः एव कः? गंगा शन्तनु पुत्रः कः? भीष्मः। गांगेय भीष्मः मूलपुरुषः वर्तते। स एव शन्तनुः यदा गंगा गता तदनन्तरं मत्स्यगन्धीं, योजनगन्धीं अथवा सत्यवतीं नामकरणम् इदानीं परिवर्तनं सञ्जातं। प्रथमं मत्स्यगन्धी, पराशरेण विवाहानन्तरं योजनगन्धी सञ्जाता। इदानीं शन्तनुना विवाहं कृत्वा तस्य नाम सत्यवती सञ्जाता। शन्तनु प्लस गंगा इज इक्वल टू भीष्म। सत्यं किल? तथैव शन्तनु प्लस सत्यवती। ततः पूर्वमेव सत्यवती पराशर तयोः पुत्रः कः? वेदव्यासः। भीष्मः नैष्ठिकब्रह्मचारी। वेदव्यासस्तु वेदव्यासः एव चिरञ्जीवी वर्तते। महाऋषिः, सप्तऋषिः, ततोपि प्रसिद्धः श्रीमहाविष्णोः अवतारस्वरूपः वेदव्यासः। तदनन्तरम् इदानीं सत्यवती वेदव्यासजन्मानन्तरं सत्यवती शन्तनुना विवाहं कृतवती। तदनन्तरं किं सञ्जातं? द्वौ पुत्रौ सञ्जातौ। देव कः? विचित्रवीर्यः, चित्राङ्गदः। चित्राङ्गदः प्रथमः, विचित्रवीर्यः द्वितीयः। चित्राङ्गदः मृतः मृगयार्थं गत्वा
विचित्रवीर्यः वर्तते किन्तु सन्तानं नास्ति नियोगबद्धञ्च वेदव्यास अनुग्रहेण विचित्रवीर्यस्य पत्नी अम्बा धृतराष्ट्रम् असूत सत्यं किल विचित्रवीर्य अंबिका इज इक्वल टू धृतराष्ट्र विचित्रवीर्य प्लस अंबालिका इज इक्वल पांडु महाराज वेदव्यास प्लस दासी विदुर एते त्रयः प्रसिद्धाः वर्तन्ते महाभारते धृतराष्ट्रः गान्धारीं परिणयं कृतवान् तस्य पुत्राः 100 कौरवाः दुस्सला पुत्रिका अपि वर्तते एषः पाण्डुमहाराजः कुन्तीं माद्रीं च परिणयं कृतवान् कुन्त्याः पुत्रः कुन्ती पांडव प्लस कुंती कर्ण विवाहात् पूर्वं सूर्य भगवतः अनुग्रहेण इति अस्य गणना न क्रियते पांडव कुंती त्रयः पुत्राः धर्मजः धर्मराजा भीमः अर्जुनः तथैव पांडव माद्री नकुल सहदेवः पंच पांडवाः 100 कौरवाः तेषां उत्पत्तिः तेषां विवाहश्च तावत्पर्यन्त कथा आदिपर्वणि निरूपितम् महाभारते कति पर्वाणि सन्ति 18 पर्वाणि 18 पर्वाणां नामानि अवश्यं कण्ठस्थीकरणीयानि यदि एकवारमेव 18 पर्वाणां कण्ठस्थीकरणं कष्टं भवति चेत् तस्य त्रिधा विभागः कर्तुं शक्यते भारतं नाम युद्धः युद्धात् पूर्वम् आदिपञ्चकं तावत्पर्यन्तं युद्धं न सञ्जातं युद्धात् पूर्वकम् आदिपञ्चकम् आदिपर्वतः आरभ्य पञ्चपर्वाणि प्री-वार पर्वास् युद्धात् पूर्व पर्वाणि सत्यं किल आदिपर्वः सभापर्वः अरण्यपर्वः विराटपर्वः तदनन्तरम् उद्योगपर्वः कृष्णः तत्र दूतरूपेण गत्वा पञ्चग्रामान् देहि इति प्रयत्नं करोति इति उद्योगः नाम प्रयत्नः क्रियते अतः उद्योगपर्वः इति युद्धात् पूर्वं पञ्चपर्वाणि आदिपर्वं सभापर्वं अरण्यपर्वं विराटपर्वं उद्योगपर्वमिति युद्धात् पूर्वं पञ्चपर्वाणि आदिपञ्चकनाम्ना कथ्यन्ते भारतं नाम युद्धः युद्धकाले कति पर्वाणि नाम कति पर्वाणि युद्धषट्कं 6 पर्वाः सेनाधिपतीनां नाम्ना तानि पर्वाणि भवन्ति प्रथमं कौरवाणां सेनाधिपतिः भीष्मः अतः प्रथमं भीष्मपर्व भीष्मनिर्याणानन्तरं कः सेनाधिपतिः द्रोणः अतः द्वितीयं द्रोणपर्व भवति द्रोणवधानन्तरं कर्णपर्व भवति कर्णस्य अनन्तरं शल्यपर्वं शल्यस्य वधानन्तरं कः सेनाधिपतिः अश्वत्थामा किन्तु अश्वत्थामा पर्वमिति न गच्छति किमर्थमित्येत् भीष्मः द्रोणः कर्णः शल्यः ते वीरोचितरीत्या युद्धं कृतवन्तः अश्वत्थामा तु मध्ये रात्रौ गत्वा पञ्च बालकान् मारयति तस्य नाम्ना पर्वनाम क्रियते वा कदापि न क्रियते किन्तु तेन ये मारिताः उपपाण्डवाः
तेषां नाम्ना तस्य पर्वस्य नामकरणं क्रियते। सौप्तिकपर्व, सौप्तिकं सुषुप्ति निद्रा, निद्रिताः उपपाण्डवाः अत्र मारिताः इति कृत्वा तस्य पर्वस्य नाम सौप्तिकपर्वमिति। पञ्चपर्वाणि सञ्जातानि। भीष्मपर्वः, द्रोणपर्वः, कर्णपर्वः, शल्यपर्वः, सौप्तिकपर्वः, न शल्यपर्वानन्तरं सौप्तिकपर्वः। तदनन्तरम् इदानीं प्रश्नः, सर्वेषां पर्वाणां नामधेयानि पुरुषाणामेव वा स्त्रीणां तु किमपि वर्तते वा न वा? अर्धमिति गच्छते, किन्तु तत्र स्त्रीणां कृते अपि एट्लीस्ट् वन्। ततः षष्ठमं पर्वं वेदव्यासेन स्त्रीपर्वम् इति कथितं। तस्य एकोऽपि पुरुषकीटकः नास्ति, एकः अपि पुरुषकीटकः, कीटकोऽपि नास्ति, पुरुषकीटकः एव नास्ति, सर्वाः अपि स्त्रियः एव। अतः स्त्रीपर्वमिति। युद्धकाले 6 पर्वाणि: भीष्मपर्वं, द्रोणपर्वं, कर्णपर्वं, शल्यपर्वं, सौप्तिकपर्वं, स्त्रीपर्वमिति। तदनन्तरं युद्धं समाप्तं। युद्ध अनन्तरं 7 पर्वाणि, 5, 6, 7 पर्वाणि। युद्धानन्तरं किं सञ्जातं? केवलं 18 एव स्थिताः। अतः शान्तिः एव भवति इति शान्तिपर्वः प्रथमम्। शान्ति अनन्तरं अनुशासनिकपर्वम्। अनुशासन हिंदी भाषायां डिसिप्लिन् पदस्य अनुशासन। प्रजासु यथा डिसिप्लिन् आनीतुं शक्यते इति तत्र उक्तम्। अतः अनुशासनिकपर्वम्। तदनन्तरं प्रथमं पर्वस्य नाम किं? शान्तिपर्वम्। तदनन्तरम् अनुशासनिकपर्वं। तदनन्तरम् अश्वमेधपर्वः। मुल्लुनु मुल्लुतो दीयालि, तेलुगु भाषायां तत्र आभाणकं वर्तते। अतः कर्ममार्गः कर्मणैव गच्छति। युद्धः नाम कर्म, तस्य पाप अपनोदनम् अश्वमेधयागेनैव भवति इति अश्वमेधयागः क्रियते। अतः तस्य नाम अश्वमेधपर्वम्। तदनन्तरं पर्वणः नाम किम्? अश्वमेधानन्तरम् आश्रमवासपर्वम्। आश्रमवासाय धृतराष्ट्रः, गान्धारी, कुन्ती वानप्रस्थाश्रमाय गच्छन्ति। अतः आश्रमवासपर्वम् इति। तदनन्तरं 16 संख्या अतिरमणीया भवति। 16 संख्या सर्वेषां कृते। महाभारतेपि 16 पर्वं नायकस्य कृते। सर्वेपि पात्रधारिणः, सूत्रधारी वर्तते श्रीकृष्णः। तस्य निर्याणं तस्मिन् पर्वणि उक्तम्। अतः तस्य पर्वणः नाम मौसलपर्वम्। मौसलं, मुसलम्, एकेनैव मुसलेन सर्वे यादवाः मृताः। अतः मौसलपर्वमिति। तदनन्तरं श्रीकृष्णनिर्याणानन्तरं महाप्रस्थानपर्वम्। महाप्रस्थानं, ग्रेट जर्नी, अन्तिमयात्रा। गम्यस्थानगमनाय पञ्चपाण्डवाः द्रौपदी च गच्छन्ति। तत् महाप्रस्थानपर्वम्। तदनन्तरं स्वर्गारोहणपर्वम्। पद्भ्यां यत् गन्तुं शक्यते तावत्पर्यन्तं महाप्रस्थानं, प्रस्थानं। तदनन्तरं प्रस्थानं न कर्तुं शक्यते। योगमार्गेण नासिके बद्ध्वा शरीरम् उपरि पक्षिरूपेण उपरि गन्तव्यं भवति। यदा योगमार्गेण प्राणवायुबन्धः क्रियते चेत् शरीरस्य वेट् गच्छति, ऑटोमेटिकली
उपरि उपरि गच्छन्ति तादृशरूपेण उपरि गन्तव्यं स्वर्गारोहणाय इति स्वर्गारोहणपर्वमिति त्रिधा विभागकरणेन भारतकथा ज्ञातुं शक्यते। युद्धात् पूर्वं पञ्चपर्वाणि, युद्धकाले षट्पर्वाणि, युद्ध अनन्तरं सप्तपर्वाणि, 5, 6, 7 totally 18 पर्वास् and one large stanzas are there in Mahabharata. तत्र आदिपर्वणि यदा मया उक्तं कौरवानां पाण्डवानां जननं, विद्याभ्यासः, कलहः, भानुमत्या दुर्योधनस्य विवाहः, द्रौपद्या पाण्डवानां विवाहः, तावती कथा आदिपर्वणि निरूपिता। जन्मतः विवाहपर्यन्त कथा, पाण्डवानां कौरवाणां कथा आदिपर्वणि निरूपिता। द्वितीयपर्व भवति पर्वणः नाम किम्? अरण्यपर्व, वनपर्व। अरण्यं वनमिति पर्यायपदानि। सभापर्व। द्वितीयपर्वं सभापर्वं भवति। सभायां द रायल् असेम्ब्ली पाण्डवाः कौरवाः किं कुर्वन्ति? सभायां जूदं खेलयन्ति। सत्यं किल? तत्र नियमः वर्तते, यः पराजितः भवति सः 12 वर्षं यावत् वनवासगमनं, 1 वर्षं यावत् अज्ञातवासः करणीयः इति एतत् सर्वमपि सभायां सञ्जातम्। द्रौपदी वस्त्रापहरणायापि प्रयत्नः कृतः सभायामेव। जूतक्रीडा, द्रौपदी वस्त्राहरणप्रयत्नः, भगवता रक्षणं क्रियते, किन्तु तत्र प्रयत्नः सभायां सञ्जातमिति कृत्वा पर्वणः नाम सभापर्वं। तस्य मुख्ये सङ्घटने जूतक्रीडा, द्रौपदी वस्त्रापहरणप्रयत्नः। तृतीयं पर्व भवति अरण्यपर्व। 12 वर्षं यावत् इदानीं वनवासाय गन्तव्यं। पञ्चपाण्डवैः द्रौपद्या सह तत्र 12 वर्षं वने स्थित्वा 12 वर्षं यापयन्ति। अतः तस्य पर्वणः नाम किमुक्तम्? अरण्यपर्वमिति। तत्र श्रीरामस्य कथापि वर्तते। रामायणे भारतकथा नास्ति, किन्तु महाभारते अरण्यपर्वणि रामोपाख्याननाम्ना श्रीरामस्य कथा अत्र वर्णिता वर्तते। एतद् अरण्यपर्वं भवति। चतुर्थं पर्वं तदनन्तरं भवति विराटपर्वं। 12 वर्षाणि अरण्ये यापितानि। तदनन्तरम् अज्ञातवासः करणीयः। अरण्ये यापितुं शक्यते 12 वर्षाणि। तत्र केवलं खादनाय किं लभ्यते? तत्र कंद, मूल, फल, तदेव भोजनं। कंद, मूल, फल अथवा गङ्गाजलं, पञ्चमं किमपि तत्र न लभ्यते। एवं रीत्या 12 वर्षाणि अतीतानि। तदनन्तरम् इदानीम् अज्ञातवासः। नाम परिवर्तनं, रूप परिवर्तनं, वेश परिवर्तनं। यदा अन्ये न जानीयुः तेन रूपेण, तेन नाम्ना, तेन उद्योगेन स्थातव्यं भवति। महत् कष्टं भवति। 12 मासं यावत् एकं सम्पूर्णं वर्षम् अज्ञातरूपेण स्थातव्यं। नामापि परिवर्तनं, रूपमपि परिवर्तनं। तत्र किमपि पूर्वसम्बन्धी किमपि एव नास्ति। इदानीं धर्मराजः कङ्कुभट्टः सञ्जातः, पुरोहितः, ज्योतिषः, ज्योतिषविद्वान् कङ्कुभट्टः। भीमसेनस्तु पाचकः, वल्लभः इति पाचकः, पाचनं करणीयम्। अर्जुनस्तु किं वक्तव्यं? न पुरुषः न स्त्री, बृहन्नला। नाम्ना ते
पुरुषाः किन्तु इदानीम् अर्जुनः न पुरुषः न स्त्री बृहन्नरः नाट्याचार्यः केवलं नाट्यं शिक्षणीयम् उत्तरायै कृते राजपुत्र्यै कृते नकुलः अश्वपालकः सहदेवः गोपालकः द्रौपदी या महाराणी इदानीं सैलन्ध्री रूपेण ब्यूटिशियन् स्पेशली फॉर हेयर सेटिंग महाराण्याः केशालङ्करणं कर्तव्यं सैलन्ध्री इति नाम्ना इति षट् अज्ञातरूपेण विराटराजनगरे विराट राजधान्यां व्यापितवन्तः अतः एतस्य पर्वस्य नाम विराटपर्वम् उत्तरगोग्रहणं दक्षिणगोग्रहणं त्रयोदशवर्ष अवधि समाप्तिरपि अस्मिन् एव पर्वणि सञ्जातं तदनन्तरं भवति किं भवति तत्र नर्तनशालायां कीचकस्य वधः अपि अस्मिन् एव पर्वणि सञ्जातं विराटपर्वण्येव कीचकस्य वधः इति तदनन्तरं भवति उद्योगपर्व उद्योगः नाम प्रयत्नः युद्धं मास्तु शान्तिर्भवतु इति शान्तिसन्देशं स्वीकृत्य श्रीकृष्णः कौरवसभां प्रविश्य हे दुर्योधन तेषाम् अर्धराज्यं तेषां दीयताम् किमर्थमित्येत् अरण्यवासः समाप्तः अज्ञातवासः समाप्तः यदि राज्यं दातुं नेच्छसि पञ्चग्रामान् दीयताम् ऐदुळ् इच्चिन चालु पंच पांडवाः पंचग्रामेषु स्थित्वा जीवनं यापयन्ति इति प्रयत्नं करोति किन्तु कौरवाः न शृण्वन्ति न केवलं न शृण्वन्ति श्रीकृष्णं बन्धितुं पाशैः बन्धितुं प्रयत्नं कुर्वन्ति तदा सः विश्वरूपं प्रदर्श्य तत्रतः गच्छति विश्वरूपं दृष्ट्वा दुर्योधनः कथयति सर्वे भीष्म द्रोण सर्वे अपि विश्वरूपम् अस्माभिः सन्दर्शनं कृतं वयम् अस्माकं जन्म चरितार्थमिति ते अङ्गीकृतवन्तः किन्तु दुर्योधनः कथयति एषः विश्वरूपः नास्ति एतत् केवलम् इन्द्रजालं म्याजिक् शो इति निन्दां कुर्वन्ति श्रीकृष्णाय एतत् अत्र सञ्जातमिति कृत्वा अस्य नाम उद्योगपर्वमिति युद्धात् पूर्वं पञ्चपर्वाणि समाप्तानि युद्धः अनिवार्यः सञ्जातः there is no other alternative they have to go for the war युद्धः नाम सेना सेना नाम सेनाधिपतिः सेनाधिपतिः पाण्डवानां कृते तु कः सेनाधिपतिः दृष्टद्युम्नः द्रौपद्याः सह उदरः सहोदरः एकस्मिन्नेव काले अग्निहोत्र गुण्डात् अयोनिजः दृष्टद्युम्नः द्रौपदी च अग्निहोत्रात् आविर्भूतः दृष्टद्युम्नः द्रौपदी च तादृश दृष्टद्युम्नः पाण्डवानां सेनाधिपतिः कौरवानां कृते भीष्मः अतः युद्धखण्डे प्रथमपर्वस्य नाम भीष्मपर्वमिति गङ्गायाः पुत्रः गाङ्गेयः नैष्ठिकब्रह्मचारी पित्रा यदा मृत्युं वाञ्छति तदा मृत्युं प्राप्नोति इति वरमपि प्राप्तवान् तादृशमहानुभावः भीष्मः भीष्मपर्वणि युद्धमेव नारब्धं युद्धात् पूर्वं भगवद्गीता आगता प्रथमं भीष्मपर्वणि एव वर्तते भगवद्गीता इति दि बेस्ट बुक इन द एंटायर यूनिवर्स तत्र सर्वं वर्तते जीवने याः समस्याः आगमिष्यन्ति तासां सर्वासां समस्यानां समाधानं गीतायाम् उपलभ्यते तादृशम् अनर्घरत्नं भगवद्गीता भीष्मपर्वणि प्रथमं वर्तते 10 दिनं यावत्
all alone Bhishma was fighting for 10 days. अष्टादश दिनेषु 10 दिनं यावत् केवलं भीष्मः एव स्वेच्छामरण वरप्राप्तः तं मारयितुं कोऽपि समर्थः नास्ति। किन्तु स एव शिखण्डीं दृष्ट्वा युद्धरङ्गात् विरामं प्राप्तवान्, स्वयं विरामं प्राप्तवान्, नाट् अन्येन नगेनापि तस्य पराजयः कृतः। तादृशमहान् भावः भीष्मः 10 दिनं यावत् युद्धं कृतवान्। तत् वर्तते भीष्मपर्वम् इति। तदनन्तरं भवति तत् भीष्मपर्वं, तत्र भगवद्गीता विश्वरूपसन्दर्शनम्, अत्रापि विश्वरूपं प्रदर्शितं श्रीकृष्णेन। प्रथमं यशोदायै प्रदर्शितवान् यदा मृत्तिकां तं भक्षितवान् इति। द्वितीये कुत्र कौरवसभायां विश्वरूपं प्रदर्शितवान्। तृतीयवारं युद्धरङ्गे अर्जुनाय विश्वरूपं प्रदर्शितवान्। तत्र यदा भीष्मः बाणवर्षम् अर्जुनोपरि पातयति तदा श्रीकृष्णः स्वस्य प्रतिज्ञामपि अपहाय प्रतिज्ञाविरुद्धमपि रथचक्रं नीत्वा भीष्मं मारयितुं प्रयत्नं करोति। तादृशः महान् पापः भीष्मपर्वं वर्तते। 10 दिनं युद्धं एकेनैव कृतं। तदनन्तरं भवति द्रोणपर्वं। सर्वेषामपि गुरुः, पाण्डवानां कौरवानां सर्वेषामपि गुरुः द्रोणाचार्यः एव। सः युद्धं कृतवान्। तस्य आध्यक्षे एव अभिमन्युवधः, पद्मव्यूहः, अभिमन्युः मारितः तस्मिन् एव द्रोणस्य आध्यक्षे एव। तादृशं द्रोणं मारयितुम् अश्वत्थामा हतः इति धर्मराजेन कथयित्वा दृष्टद्युम्नेन द्रोणस्य हत्या क्रियते इति द्रोणवधपर्यन्तकथा द्रोणपर्वणि निरूपितं वर्तते। तदनन्तरं द्रोणानन्तरं कर्णः। कर्णः नाम साक्षात् सूर्यस्य पुत्रः, न केवलं कर्णः, दानवीरशूरकर्णः इति। दानविषये कर्णसदृशः यः कोऽपि नास्ति, तादृशः महावीरः कर्णः। किन्तु सोऽपि पञ्चशापवशात्, पञ्चशापाः आगताः। मातृशापः, गुरुशापः, भूमिशापः, गोशापः, ब्राह्मणशापः। पञ्चशापग्रस्तः सूर्यः अस्तं गतः, तस्य पुत्रोऽपि अस्तं गतः इति कर्णपर्वणि निरूपितं वर्तते। तदनन्तरं शल्यपर्वम् इति। वास्तविकतया शल्यः माद्र्याः अनुजः, साक्षात् अनुजः माद्री। किन्तु यदा युद्धं कर्तुम् आगतः तदा दुर्योधनः तं वशीकृत्य कौरवपक्षे स्थापितवान्। अतः शल्यः अत्र सेनाधिपतिः सञ्जातः। शल्योऽपि युद्धं करोति। तत् शल्यपर्वणि तत् वर्तते। जयद्रथस्य तत्र एतादृशरूपेण सर्वेषामपि हत्या शल्यपर्वणि एव समाप्तं वर्तते। शल्य अनन्तरं शल्यानन्तरं वास्तविकतया शल्यात् पूर्वमेव शल्यस्य आध्यक्षे एव दृष्टद्युम्नः न दुर्योधनस्य अनुजः दुःशासनः मारितः। तं मारयित्वा तस्य रक्तं नीत्वा किञ्चित् पानं कृत्वा
अन्यत् रक्तशेषं द्रौपद्याः केशानां तैलमिव अलङ्करणं कृतवान् भीमः। तत् दृष्ट्वा दुर्योधनः ततः पलायनं गत्वा एकस्यां सरस्यां प्राणरक्षणं कुर्वन् आसीत्। तदा अश्वत्थामा आगत्य मां सेनानायकं कुरु, यत् भीष्मेण द्रोणेन कर्णेन शल्येन न कृतं तत् अहं साधयिष्ये इति उक्त्वा रात्रौ गत्वा पञ्च उपपाण्डवान् मारयति। अत्र सुप्तिताः पञ्च उपपाण्डवाः मृताः इति अस्य पर्वणः नाम कृतं सौप्तिकपर्वं। सौप्तिकपर्वम् इति युद्धः समाप्तः। 18 दिनानि सञ्जातानि। इदानीं स्त्रीपर्वमिति। अस्यां केवलं स्त्रियः एव सन्ति। एकोऽपि पुरुषकीटकः अपि नास्ति स्त्रीपर्वे। सर्वाः अपि स्त्रियः एव। कीदृश्यः स्त्रियः नाम तत्र तासु स्त्रीषु काश्चन पतिविहीनाः, काश्चन पुत्रविहीनाः। पतिः मृतः इति काश्चन रोदनं कुर्वन्ति, पुत्रः मृतः इति काश्चन रोदनं कुर्वन्ति। रोदनम् अकुर्वती एकापि स्त्री तत्र नास्ति, कौरवपक्षे या पाण्डवपक्षे। प्रथमं यदि पाण्डवपक्षे पश्यन्तु, कुन्ती वर्तते। प्रथमपुत्रः कर्णः मृतः इति सा रोदनं करोति। द्रौपदी पञ्च पाण्डवाः, पञ्च उपपाण्डवाः पुत्राः, पञ्चपुत्राः मृताः इति सा रोदनं करोति। उत्तरा पतिः अभिमन्युः मृतः इति उत्तरः अपि रोदनं करोति पाण्डवपक्षे। तत्र कौरवशिबिरे तु किं कथनीयं, शतपुत्राः मृताः। एकः न, द्वौ न, त्रयो न, 10 न, 20 न, 100 पुत्राः मृताः। शतपुत्राः मृताः। जामाता च जयद्रथस्य मृतः इति सा रोदनं कुर्वती सूर्योदये तदनन्तरं पुत्रान् स्पर्श कर्तुं न शक्यते। किमर्थं चेत् दर्शनं न करोति, तत्र पट्टं बन्धितं वर्तते। अतः एकवारं स्पर्शदर्शनं करोमि इति एकैकस्य पुत्रस्य सकाशे गत्वा, अरे दुर्योधन, मया जन्म दत्तम्, इदानीं मृतिं प्राप्नोषि इति रोदनं कुर्वन् एकैकं सर्वाणि अङ्गानि स्पर्शनं कुर्वन् प्रातःकाले सूर्योदये आरब्धं। सूर्यः अस्तङ्गतः, किन्तु तत्र पुत्राणां मृतकळेबराणि शिष्टानि वर्तन्ते इति तेलुगु भाषायां तिक्कन तत् स्त्रीपर्वम् अनुवादं कुर्वन्, अनुवादः नाम इदानीन्तनकाले एव अनुवादः नास्ति। यः अनुवादकर्ता एकं लिपिकं स्थापयति, यथा वेदव्यासः गणपतिं लिपिकरूपेण स्थापितवान्, तथैव अयं कथयति लिपिकेन लेखनीयं भवति। तथा अस्माकं तिक्कनसोमयाजिनः कृते एकः गुरुनाथः इति लेखकः लिपिकरः आसीत्। तं गुरुनाथं प्रति गुरुनाथः किं वक्तव्यं रे, गान्धार्याः दुरवस्था दुस्थितिः, शतपुत्राः मृताः इति एकेन नेत्रेण गंगा, अन्येन नेत्रेण यमुना अश्रूणि त्यजति, दुःखम् अनुभवति रे। किं वक्तव्यं, येमि सेप्पुदु गुरुनाथ इति गुरुनाथं सम्बोध्य सः उक्तवान्, येमि सेप्पुदु, किं वक्तव्यं मया। सः लिपिकरः तदपि ग्रन्थे लिखितवान्, येमि सेप्पुदु गुरुनाथ। अत्र तिक्कनसोमयाजी स्वस्य हृदय भावनाम् आविष्कुर्वन्, अरे गुरुनाथ किं वक्तव्यं रे, तस्याः दुःखं दृष्ट्वा मम हृदयमपि द्रवीभूतं वर्तते।
अतः किं वक्तव्यं रे इति सः उक्तवान् किन्तु लिपिकरः गुरुनाथः एमिसेप्पुदु गुरुनाथ इति लिखितवान् महाभारते एव लिखितवान् इदानीं तत्र निष्कारणं निवारणं कर्तुं न शक्यते एकवारं लेखनमेव शिलालेखः तत् तदा लिखनम् उक्तवान् भवतु नाम रे तत्र अर्ध अनुस्वारं स्थाप्यताम् एमिसेप्पुदु गुरुनाथ नाम परिच्छिन्नलिङ्गं सः कथयन् एवम् उक्तवान् रीत्या इति इदानीन्तन महाभारतेपि एषा पङ्क्तिः वर्तते तादृशी करुणामय प्रसङ्गः स्त्रीपर्वं भवति युद्धं समाप्तम् इदानीं युद्धानन्तरं कति पर्वाणि शान्तिसप्तकमिति शान्तिसप्तकं प्रथमं आदिपञ्चकं युद्धषट्कम् इदानीं शान्तिसप्तकम् यदा सैक्लोन् तुफान् गच्छति चेत् तदनन्तरं शान्तिरेव परमशान्तिरेव भवति केवलम् 18 एव वर्तन्ते तेषु 5 पाण्डवाः एवं रीत्या तेषां परिपालनमपि सुखकरं वर्तते इति तस्य वर्णनः नामकृतं शान्तिपर्वमिति शान्तिपर्वणि नाम कथं शान्तिः स्थापनीया इति तत्र वर्तते शान्तिपर्वमिति तदनन्तरं शान्तिपर्वं तत्र भीष्मः बाणशय्यायाम् एव सुप्त्वा पाण्डवेभ्यः ज्ञान उपदेशं प्रददाति तत् शान्तिपर्वमिति तत्रैव अनुशासनिकपर्वमपि अनुशासन नाम प्रजासु केन रूपेण अनुशासनं स्थापयितुं शक्यते तज्ञः केवलम् एकः भीष्मः एव वर्तते अतः पञ्चपाण्डवाः भवद्भिः तत्र गन्तव्यं भीष्मात् ज्ञातव्यमिति श्रीकृष्णः पञ्चपाण्डवान् नीत्वा धर्मराजस्य सकाशात् धर्म उपदेशं प्राप्नोति तत्र धर्म उपदेशः भवति कः पर्वः अनुशासनिकपर्वः अस्मिन्नेव पर्वणि विष्णुसहस्रनामं वर्तते विष्णुसहस्रनामं तत्र भीष्मेण श्रीकृष्णं सम्बोध्य श्रीकृष्ण उत्तरायणं सम्प्राप्तः अहं शरीरं त्यक्तुमिच्छामि तव सहस्रनामानि उच्चारयन् त्वामेव दृष्ट्वा एतत् शरीरं त्यक्तुमिच्छामि श्रीकृष्ण इति श्रीकृष्णं सम्बोध्य अनुशासनिकपर्वणि एव विष्णुसहस्रनामं विश्वं विष्णुर्वशत्कारो भूतभव्यभवत्प्रभुः इति तत्र कति श्लोकाः सन्ति ఎన్ని శ్లోకాలు ఉన్నాయి విష్ణు సహస్రనామంలో వాస్తవికతయా అష్టోత్తర శతం భవితవ్యం కింటు తత్ర సప్తోత్తర శతమేవ వర్తంతే అతః వనమాలి గదీశాంగి ఇతి శ్లోకం అంతిమం శ్లోకం ద్వివారం ఉచ్చారయామः తథా అష్టోత్తర శతం భవతి एतस्य माहात्म्यं किमिति चेत् 27 नक्षत्राणि सन्ति एकैकस्य नक्षत्रस्य 4 पादाः भवन्ति सर्वेपि वयं सर्वेपि अत्र प्रपञ्चे ये स्थिताः सर्वेपि एतस्मिन्नेव अष्टोत्तरशतपादेषु विभक्ताः भवन्ति మనందరికి కూడా ఒకటి ఉంటుంది ఒక జన్మ నక్షత్రం ఉంటుంది ఇప్పుడు నాది ఉత్తరాషాఢ ద్వితీయ పాదము తదా క్రమః మయా ద్రష్టవ్యः అత్ర 108 నక్షత్ర పాదాని సంతి తత్ర 108 విష్ణు సహస్రనామ శ్లోకాः సంతి ఏకైకస్య శ్లోకే క్రమేణైవ యథాసంఖ్యం తస్య बाधा निवारक मंत्रः यतः एषः भवति यथा मम कृते उत्तराषाढ द्वितीयं वर्तते संख्या वर्तते
तादृशी संख्यायाः सदृशी श्लोकः कः वर्तते तस्य पारायणं मया कर्तव्यं। यथा कापि बाधा गमिष्यति चेत् तस्य श्लोकस्य मन्त्रस्य उच्चारणेन बाधाभ्यः विमुक्ताः भवामः। तत्र सर्वैः अपि अनुभूतं वर्तते। तादृशं महत् वर्तते विष्णुसहस्रनामं। विष्णुसहस्रनामम् उच्चारन् श्रीकृष्णं पश्यन् भीष्मः निर्याणं प्राप्नोति। अतः एतस्य पर्व अनुशासनिक पर्वम् इति नामकरणं कृतं। तदनन्तरम् अश्वमेध पर्वः कर्मणैवैः कर्मनिर्हारः भवति। मुल्लुनु मुल्लुतोने दीयालि। युद्धकर्म जनितं पापमपि कर्ममार्गेणैव यज्ञानुष्ठानेनैव नश्यति इति श्रीकृष्णः धर्मराजेन अश्वमेधयागं कारयति। अतः एतस्य पर्व अश्वमेधपर्वम्। धर्मराजेन अश्वमेधयागः अनुष्ठितः इति कृत्वा अस्य पर्वणः नाम किं कृतम्? अश्वमेधपर्वम् इति। तत्र सत्तुप्रस्थकथा इति वर्तते। तदपि अश्वमेध नाम वैभवं प्रदर्शयितुं यज्ञः न करणीयः। अन्तरात्मशुद्धये यत्किमपि क्रियते चेत् तदपि महायज्ञादपि अधिकमिति सत्तुप्रस्थकथा वर्णयति। तद् अश्वमेधपर्वम् इति। तदनन्तरं आश्रमवासिकपर्वम्। आश्रमः नाम कः? कति आश्रमाः सन्ति अस्माकं? कति आश्रमाः सन्ति? चत्वारि। ब्रह्मचर्यं इदानीम् अस्माकं सर्वेषामपि आश्रमं तदेव। अद्वितीयं द्वितीयं गृहस्थाश्रमं। किन्तु अन्यानि आश्रमाणि अस्माभिः न अनुष्ठीयते। एतत् सत्यम् अङ्गीकर्तव्यमेव। यदि अस्माभिः वानप्रस्थाश्रमः स्वीक्रियते वा सन्यासाश्रमः स्वीक्रियते वा कदापि न स्वीक्रियते। अस्माकं कृते आश्रमाः द्वावेव। ब्रह्मचर्याश्रमः बिफोर मैरिज, प्री मैरिज and post marriage. Direct from there to death, that's all. No question of going to Vanaprastha or going to. But चत्वारः आश्रमाः विलोकिताः वर्तन्ते इति विदुरः धृतराष्ट्रः भवद्भिः वानप्रस्थाश्रमः गन्तव्यम् अद्य रात्रौ गम्यताम् इति यदा उच्यते तदा धृतराष्ट्रः गान्धार्या सहितः कुन्ती अपि गच्छति। त्रयः वानप्रस्थाश्रमाय गच्छन्ति। अतः एतस्य पर्वस्य नाम आश्रमवासपर्वः इति। तदनन्तरं भवति मौसलपर्वः। मुसलं అంటే ఒక రోకలి। संस्कृत कार्यवर्गः एतत् संस्कृत तेलुगु अकाडेम्यां यदा आगमिष्यामि तदा माता समीचीना, मातृभाषा अपि समीचीना, किन्तु अस्माकं धर्मः, अस्माकम् इदानीं सामयिकधर्मः संस्कृतभाषा भवति। तदा मम संस्कृतमपि तेलुगु सदृशमेव वर्तते, नष्टं नास्ति भवतां। तदनन्तरं भवति मौसलपर्वः। वास्तविकनायकः महाभारतः। कौरवाः सन्ति प्रतिनायकाः, पाण्डवाः सन्ति नायकाः, किन्तु ते सर्वे अपि पात्रधारिणः। वास्तविकतया निर्देशकः वर्तते, सूत्रधारः वर्तते, सः श्रीकृष्णः। किं सञ्जातं श्रीकृष्णस्य इति ज्ञातुम् एषः पर्वः आगतः, मौसलपर्वः। ఏకేనైవ ముసలేన ఒకే ఒక రోగలితో యాదవ వంశః సర్వః శ్రీకృష్ణः బలరామः సర్వే సర్వాశ్చ యాదవ వంశः एव నిర్మూలనం సంజాతమితి అస్య పర్వస్య నామకరణం కృతం మౌసలపర్వం। శ్రీకృష్ణस्य కతి పత్న్యः सन्ति? ఎంతమంది భార్యలు శ్రీకృష్ణునికి?
మంది మహారాణులు వాస్తవికతయా 16,000 अष्टोत्तर 16,000 पत्न्यः सन्ति एकैकस्यां पत्न्यां 10 पुत्रान् अजीजनत् अंदरिकी समानंगा every wife was blessed by 10 sons only 10 sons 10 पुत्रान् अजीजनत् that is the family of Sri Krishna. Among all the wives 3 wives are highly beautiful. Number 1 is evaru Veerajala Garada Nayanati. She has that much Saundarya Garbham. She says that one, my husband never crosses my sentence. He is in my fingertips. Satyabhama, Pativrata Shiromani, Rukmini, Tadaiva Tritiya, Jambavati. Jambavati, Bahu Sundari. एताभ्यां ताभ्यामपि प्रतिस्पर्धां करोति जाम्बवती. जाम्बवत्याः पुत्रः साम्बः. स साम्बः एकवारं गर्भिणीवेषं धृत्वा सप्तर्षीन् परीक्षितुं प्रयत्नं करोति. मम पुत्रः भवति वा पुत्रिका भवति वा इति पृच्छति. तथा सप्तर्षयः कथयन्ति पुत्रः नास्ति पुत्रिका नास्ति तव एकं मुसलं भवति. तेनैव मुसलेन भवन्तः सर्वे यादववंशः एव निर्मूलं गच्छति इति शापं प्रददाति. तथा एकैनैव मुसलेन सर्वे यादवाः श्रीकृष्णः बलरामः सर्वे सर्वस्य मृताः इति अस्य पर्वस्य नामकरणं कृतं मौसलपर्वं. मुसलमेव प्रधानकारणम्. अत्र मौसलपर्वमिति. तथा धर्मराजा कथयति यथा अर्जुनः आगत्य जातः अस्माकं सखा अस्माकं मित्रम् अस्माकं प्राणः इदानीं श्रीकृष्णः एव नास्ति इति कथयति. तथा धर्मराजः कथयति अस्माभिः अत्र न स्थातव्यं. यदा कृष्णनिर्याणं भवति कलिप्रवेशः भवति अस्मिन् घोरे कलियुगे अस्माभिः न स्थातव्यम् इति पंच पांडवाः द्रौपदी सहिताः महाप्रस्थानं कुर्वन्ति. यत्रतः आगताः पुनः तत्र गन्तव्यं. महाप्रस्थानं यत्र यस्मात् वयम् आगताः तत्र पुनः गन्तव्यमिति महाप्रस्थानं. पद्भ्यां चलन्तः 6 पञ्चपाण्डवाः द्रौपदी तत्र गच्छन्ति. यावत् पर्यन्तं भूमिः वर्तते ततः भूमिरेव नास्ति. किं कर्तव्यम्? आरोहणं कर्तव्यं. यदा पक्षिः गच्छति उड्डयनं करोति तदा अस्माभिरपि उड्डयनं कर्तव्यं. तत्र पद्भ्यां गन्तुं न शक्यते. तत्र भूमिरेव नास्ति. उपरि गन्तव्यं. स्वर्ग आरोहणं योगमार्गेण प्राणवायुं निरुच्य यदा प्राणवायुनिरोधः क्रियते चेत् तस्य शरीरस्य तत्र लघिमा भवति. वेट् लेस् वेट् उपरि उपरि शरीरम् उपरि उपरि एव पक्षी इव गच्छति. तेन रूपेण उपरि स्वर्गम् आरोढं कृतवन्तः 6. तत्र द्रौपदी पतति. सहदेवः नकुलः अर्जुनः भीमः केवलं शुनकेन साकं धर्मराजः एकः एव स्वर्गारोहणं करोति इति स्वर्गारोहणपर्वेण महाभारतं समाप्तिं गच्छति. महाभारतं नाम पञ्चमं वेदः. वेदः एव पञ्चमं वेदः इति यत् वेदे वर्तते तत् सर्वमपि महाभारते वर्तते इति वेदव्यासेन प्रतिपादितं वर्तते. समयः अपि समाप्तः. अतः अत्रैव मम वाण्याः विरामं करोमि. शुभं भवतु. ऐभोः मित्राणि महाभारतम् इति इतिहासकाव्यस्य प्रवचनं श्रुतं.
कोऽपि प्रश्नः सन्देहः जिज्ञासा च अस्ति चेत् पृच्छतु సార్ ఇది అశ్వమేధ యాగం చేస్తున్నారు కదా, అప్పుడు సెకండ్ టైం మళ్ళీ గీత చేస్తారా? సెకండ్ టైం అర్జునుడికి గీత మళ్ళీ ఒకసారి గుర్తు చేస్తారు.